अथ एकादशोऽध्यायः सूर्यपरिक्रमायोगः। श्रीधरा उवाच अहं सूर्यस्य तेजोमण्डलस्य परितः नित्यं भ्रमामि नियतेन पथा धृता। एकेन वर्षेण समाप्य यात्रां जीवानां जीवनहेतुर्भवाम्यहम्। न मम भ्रमणं केवलं गमनं न च धैर्यं केवलं धरणं। कालस्य चक्रं मया संचरति ऋतूनां लीला मया प्रवर्तते। यदा सूर्यः मम समीपे भवति तदा ग्रीष्मस्य प्रभा वर्धते। यदा दूरत्वमुपैति भानु शैत्येन भूमिर्विलसति। वर्षस्य प्रत्येकदिने अहं नूतन सौन्दर्यमावहामि। प्रत्येक मासे भिन्नरूपा भूतानां पालन करोम्यहम्। अहर्निशं मम गतिः सूक्ष्मा वर्षेण दृश्यते सम्यक्। नित्यकर्मणि स्थितयाः मम लीला ब्रह्मणः विधानम्। इति सूर्यपरिक्रमायोग नाम एकादशोऽध्यायः। अथ द्वादशोऽध्यायः ऋतुचक्रयोगः। श्रीधरा उवाच अहं सूर्यस्य तेजोमण्डलस्य परितः नित्यं भ्रमामि नियतपथा धृता। एकेन वर्षेण समाप्य यात्रां लोकस्य तोषणकारिणी भवाम्यहम्। मम गतिर्नित्यं न दृश्यते शीघ्रं परं संवत्सरे फलमावहाति। कालचक्रस्य गुह्यं रहस्यं मया धृतं सृष्टिहिताय नित्यम्। सूर्यस्य सान्निध्ये तपो वर्धते दूरस्थायां शैत्यं जगति भवति। एवं मदीया परिभ्रमण लीला जीवनधारां सम्यक् वहन्ति। वर्ष परिक्रमे मम धर्मोऽयं भूतहिताय विधिना स्थापितः। सूर्यपुत्रीव तेजसा युक्ता सर्वं विश्वं धारयाम्यहम्। यः श्रद्धया एतत् रहस्यं वेति मम भ्रमणं चिन्तयते सुधीः तस्य जीवनं सम्यक् भवति। कालोऽपि तं न बाधते। इति ऋतुचक्रे योगः प्रथम अंशः। द्वादशोऽध्यायः ऋतुचक्रयोगः। वसन्ते पुष्पे पृथिवी हसति ग्रीष्मे तपसां बीजं पचति। वर्षासु मेघे छित्रानन्दन्ते शरदि निर्मला शोभते। हेमन्ते शीतं मृदु भवति शिशिरे च हिमवर्षणम्। एवं षड्ऋतूणां चक्रेण जीवनधर्मः प्रवर्तते। ऋतवः मम वस्त्रभेदा नानारूपा मम लीलिका। एकैकस्या मृतु सुभिन्ना सुष्ठे शोभा प्रतीयते। यः ऋतुचक्रे मया दत्तं सम्मानेन स्वीकुरुते तस्य दानं बलं चायुः वर्धते नात्र संशयः। अथ त्रयोदशोऽध्यायः मासमाला योगः। चैत्रो मम नवजीवनस्य द्वारं वैशाखः पुष्टि वहति शुभां। ज्येष्ठे तपः आषाढे मेघा श्रावणे हरितिमा विभाति। भाद्रपदे धान्यर्लहर्य आश्विने निर्मलं नभः। कार्तिके दीपमालिका रम्या मार्गशीर्षे शान्तिरोत्तमा। पौषे शिशिरस्य स्पर्शो गाढः माघे स्थैर्य तपस्य च। फाल्गुने रंगोत्सेवनं प्रकृत्यं नृत्यति हर्षिता। एवं द्वादशे मासमाला मम कंठे शोभते सदा। कालहारस्य मुक्ता फलानि जीवनं पोषयन्ति सर्वदा। इति मासमाला योगे त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः दिनरात्रि योगः। सूर्योदयेन कर्म जाग्रति प्रभाते जीवनं हसति। मध्याह्ने तेजो बलं ददाति सायं शान्तिः अवतरति। रात्रौ चन्द्रप्रभया भूमिः स्वप्नलोकं प्रवेशति। निशायां विश्रामम् एव नवशक्तिः कारणं भवेत्। दिनः कर्मयोगस्य समयः रात्रिध्यानस्य अवसरः। उभयोरेकेन जीवनं पूर्णतां समुपैति। इति दिन रात्रि योगः।
नाम चतुर्दशोऽध्यायः। अथ पञ्चदशोऽध्यायः उत्तरायण दक्षिणायन योगः। उत्तरायणे प्रकाशो वर्धते, दक्षिणायने शान्तिर्भवति। अयनद्वयं कालधारा मम गात्रे प्रवहति। यदा सूर्यः उत्तरं यान्ति तेजो दीर्घं दृश्यते, दक्षिणे पुनरायाते विश्रान्तिर्जगति भवति। एतयोः सन्तुलनेन जीवनं धर्मप्रतिष्ठितः, न अधिकं न न्यूनं किञ्चित् समता मम स्वरूपकम्। इति उत्तरायण दक्षिणायन योगः नाम पञ्चदशोऽध्यायः। अथ षोडशोऽध्यायः कालचक्रयोगः। क्षणः क्षणेन मिलित्वा दिनं दिने पक्षः समजायते, पक्षेर्मासः मासेर्वर्षं वर्षे युगं प्रवर्तते। कालो न कस्यापि तिष्ठति, नित्यं गच्छति सागरवत्। यं समयं मानयति धीरः, सिद्धिं प्राप्नोति निश्चयम्। मम चक्रे कालदेवः नृत्यति ब्रह्मनिर्देशतः, यत्र सर्वं प्रवहति तत्रैव शान्तिः वर्तते। इति कालचक्रयोगे नाम षोडशोऽध्यायः। अथ सप्तदशोऽध्यायः जीवनपोषणयोगः। ऋतुभिः मासैः दिनरात्रिभिः जीवानां पालनं भवति। बीजं वृक्षः फलं पुष्पं कालेनैव समृध्यति। गावः पक्षिणः नरनारी वनानि जलधयो अपि च मम गोदयां वर्धयन्ते स्नेहेण धैर्येण नित्यम्। अन्नपूर्णां मम स्वरूपा पोषणी सर्वजीविनां, भक्त्या यः भूमि वन्दन्ते तस्य जीवनं सुखमयम्। इति जीवनपोषण योग नाम सप्तदशोऽध्यायः। अथ अष्टादशोऽध्यायः विश्व समन्वय योगः। सूर्यः पिता, चन्द्रः सहोदरः, नक्षत्राणि मित्ररूपिणः, अहं धरा सर्वधारिणी विश्वकुटुम्बस्य मध्यगा। यत्किञ्चित् दृश्यते लोके सर्वं परस्परबद्धकं, न कोऽपि पृथक् न कोऽपि दूरः, एकमेव विश्वजीवनम्। यः सर्वेषु मम रूपं पश्येत् सूर्ये चन्द्रे जलेऽपि च, स विश्वधर्मं समासाद्यं शान्ति परममाप्नुयात्। इति पृथ्वीगीता समाप्ताः। धर्मज्ञान प्रकाशिनी भूतेषु मैत्री, हृदय करुणा, विश्वे शान्तिः सदा भवेत्। फलश्रुतिः यः पठेत् पृथ्वी गीता वे श्रद्धा भक्ति समन्वितः, तस्य शान्तिर्भवेदन्तः, धैर्यं चापि प्रवर्तते। धनं धान्यं च सौभाग्यम् आरोग्यं च दिने दिने, भूमेः प्रसादतः सर्वं लभते नात्र संशयः। ओम पृथिव्ये नमः, ओम वसुन्धराय नमः, ओम शान्तिः शान्तिः शान्तिः।